मित्राणि नमस्कारः। दशमश्रेण्याः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं रचनात्मकं लेखनम् इति विषयं पठामः। अस्य अभ्यासस्य प्रथमे भागे वयं पत्रलेखनं कथं कर्तव्यम् इति पठिष्यामः। मित्राणि, पत्रलेखनस्य विशिष्टं महत्त्वं भवति। पत्रलेखनं कथं करणीयम् इति अधुना ज्ञास्यामः। पत्रलेखनात् पूर्वम् अस्माभिः केचन अंशाः मनसि स्थापनीयाः। प्रथमः अंशः, प्रारम्भे यस्मात् स्थानात् पत्रं वयं लिखामः तस्य स्थानस्य नाम, पत्रसङ्केतः च लेखनीयः। यथा देहली अथवा देहलीतः 27,400 2 चिस्ती चमनः नैबस्ती देहली 1 1 0 0 0 7। द्वितीयः अंशः, स्थानस्य नामतः अधः तस्य दिनस्य तिथिः अथवा दिनाङ्कः लेखनीयः। यथा 25 दिनाङ्कः, द्वितीयः मासः, 1920। तृतीयः अंशः, सम्बोधनं तथा कुशलवार्ता। यं प्रति पत्रं लिखामः तस्य सम्बोधनं कुर्मः। पत्रलेखने विविधानि सम्बोधनानि भवन्ति। यदि वयं ज्येष्ठानां सम्बोधनं कुर्मः तर्हि मान्ये, पूज्ये, आदरणीये, माननीये, महोदये, भगिनी इत्येतेषां शब्दानां प्रयोगः स्त्रीलिङ्गे भवति। एवमेव मान्या, पूज्य, आदरणीय, माननीय, महोदय, भ्रातः इत्यादीनां सम्बोधनपदानां प्रयोगः पुल्लिङ्गे भवति। यदि कनिष्ठेभ्यः अथवा मित्रेभ्यः पत्रं लिख्यते तर्हि प्रिया, सौम्या, प्रियबन्धो, प्रियसखी, मित्रा, बन्धुवरा इत्यादिभिः शब्दैः सम्बोधनं क्रियते। पत्रे सम्बोधनलेखनस्य अपि एकं विशिष्टं स्थानं भवति। स्थानसङ्केतस्य वामतः किञ्चित् अधोभागे सम्बोधनवचनं लेखनीयम्। यथा माननीयाः पितृवर्याः। चतुर्थः अंशः, सम्बोधनं कृत्वा नमस्कारवचनानि अथवा आशीर्वचनानि लेखनीयानि। ज्येष्ठेभ्यः नमस्कारवचनानि लेखनीयानि। यथा नमस्कारः, प्रणामः, चरणवन्दनं, सादरं प्रणमामि, नमस्ते इत्यादि वचनानां प्रयोगः भवति। कनिष्ठेभ्यः आशीर्वचनानि लेखनीयानि। यथा आयुष्मती भव, यशस्विनी भव स्त्रीलिङ्गे, आयुष्मान् भव, यशस्वी भव इत्यादि पुल्लिङ्गे। नमस्कारः अथवा आशीर्वचनं सम्बोधनस्य अधः लेखनीयम्। यथा सादरं प्रणमामि। पञ्चमः अंशः, पत्रस्य प्रतिपाद्यः विषयः। यं विषयं वयं लेखितुम् इच्छामः सः विषयः पत्रस्य प्रतिपाद्यः भवति। पत्रस्य प्रतिपाद्यः विषयः विस्तरेण लेखनीयः। अत्र वाक्यानि सुस्पष्टानि, सरलानि च भवेयुः। यथा अत्र कुशलं तत्रास्तु, अहं परीक्षायाः सज्जायां व्यस्तः आसम् इत्यादि। षष्ठः अंशः, पत्रं समापयितुं केचन अंशाः मनसि स्थापनीयाः। पत्रस्य अन्ते पुनः नमस्कारः,
धन्यवादः अथवा निवेदनं कर्तव्यम्। यथा सर्वेभ्यः मम प्रणामाः निवेदनीयाः। ततः परं भवदीया, त्वदीया, विश्वासिनी, भवतः पुत्री, भवतः मित्रं, भवदीयः, त्वदीयः, विश्वासी, भवतः पुत्रः इति प्रयोगः भवति। यथा भवतां प्रिया पुत्री। तदनन्तरं यः पत्रं लिखति सः स्वकीयं हस्ताक्षरं करोति। यथा सुषमा। सप्तमः अंशः पत्रस्य आवरणम्। पत्रस्य आवरणे यस्मै पत्रं लिखितम् अस्ति तस्य जनस्य पत्रसङ्केतः पिन्कोड् संख्या सहितं लेखनीयः भवति। पत्रसङ्केतं लिखित्वा पत्रं पत्रपेटिकायां स्थापनीयम्। अधुना पत्रलेखनस्य आरम्भं कुर्मः। सुकन्या कोल्कातानगरे छात्रावासे निवसति। सा विद्यालयतः शैक्षिकभ्रमणाय भुवनेश्वरं गन्तुम् इच्छति। एतदर्थम् अनुमतिं राशिं च प्राप्तुं सा नवदिल्लीस्थं पितरं प्रति पत्रम् एकं लिखति। मञ्जूषातः पदानि विचित्य पत्रे रिक्तस्थानानि पूरयन्तु। आदौ पत्रं पठामः। पत्रे कुत्र कुत्र रिक्तस्थानं वर्तते इत्यपि पश्यामः। मञ्जूषायां के शब्दाः सन्ति इत्यपि अवलोकयामः। छात्रावासः, राजकीयः विद्यालयः। तिथिः 25 दिनाङ्कः, द्वितीयः मासः, 1920 वर्षम्। माननीयाः पितृवर्याः, सादरं प्रणमामि। भवतः पत्रं प्राप्तम्। मम परीक्षा समाप्ता। परीक्षापत्राणि अतिशोभनानि जातानि। यावत् परीक्षापरिणामः न आगच्छति तावत् आगामिमासस्य प्रथमसप्ताहे विद्यालयस्य अध्यापिकाः अस्मान् शैक्षिकभ्रमणाय नेष्यन्ति। अहमपि ताभिः गन्तुम् इच्छामि। एतदर्थं मया कक्षाध्यापिकायै रूप्यकाणि दातव्यानि सन्ति। अतः यदि अनुमतिः तर्हि अहमपि गच्छेयम्। ज्ञानवर्धनार्थम् एतत् अतिरिच्य अवसरं न पश्यामि। अतः कृपया उपर्युक्तं राशिं प्रेषयित्वा माम् अनुगृहीतां कुर्वन्तु। सर्वेभ्यः निवेदनीयाः। भवतां प्रिया सुकन्या। पत्रवेष्टनम्। सविधे श्रीप्रणवभट्टाचार्यः, 26, चितरञ्जनपार्कः, नवदिल्ली। मित्राणि, अधुना मञ्जूषायां ये शब्दाः सन्ति तान् पश्यामः। प्रणामाः। सः कोल्कातातः स्यात्। 500 110019 भुवनेश्वरं प्रथमसत्त्रीया मम पुत्री इति। पत्रस्य प्रथमं रिक्तस्थानं वयं पश्यामः। वयं पूर्वं पठितवन्तः खलु? पत्रस्य आरम्भे यस्मात् स्थानात् पत्रं लिख्यते तस्य स्थानस्य नामोल्लेखः भवति इति। पत्रं कुतः लिख्यते इत्यस्य स्थानस्य उल्लेखः नास्ति। अतः मञ्जूषायां तत्पदं पश्यामः। पत्रं कुतः लिख्यते? पत्रं कोल्कातातः लिख्यते। अतः कोल्कातातः इति पदं रिक्तस्थाने पूरयामः। अधुना अग्रिमे रिक्तस्थाने किं पदं पूरणीयम् इति पश्यामः। पत्रं पठित्वा वयं वक्तुं शक्नुमः यत् अग्रिमे रिक्तस्थाने
परीक्षासम्बन्धितः शब्दः अपेक्षितः अस्ति। अधुना परीक्षा सत्रेषु भवति। मञ्जूषायां प्रथमसत्रीया इति परीक्षासम्बन्धितः शब्दः वर्तते। अतः रिक्तस्थाने प्रथमसत्रीया इति पदं लिखामः। तृतीयं रिक्तस्थानं पश्यामः यत् अस्मिन् रिक्तस्थाने किं पदं पूरणीयम् इति। पत्रं पठित्वा वयं वक्तुं शक्नुमः यत् अत्र सम्बन्धयुक्तं पदं भवेत्। सम्बन्धे षष्ठीविभक्तिः भवति। मञ्जूषायां षष्ठीविभक्तियुक्तं पदं पश्यामः। मञ्जूषायां षष्ठीविभक्तियुक्तं पदं मम इति अस्ति। अतः रिक्तस्थाने मम इति पदं पूरयामः। चतुर्थं रिक्तस्थानं पश्यामः। अत्र कस्यचित् स्थानस्य नाम अपेक्षितम् अस्ति। मञ्जूषायां स्थानस्य नाम पश्यामः। मञ्जूषायां स्थानयुक्तं पदं भुवनेश्वरम् इति अस्ति। अतः भुवनेश्वरम् इति पदं रिक्तस्थाने पूरयामः। पञ्चमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने साकम् इत्यस्य पर्यायः शब्दः अपेक्षितः अस्ति। मञ्जूषायां साकम् इत्यस्य पर्यायः शब्दः सः इति अस्ति। सः इति शब्दं रिक्तस्थाने पूरयामः। षष्ठं रिक्तस्थानं पश्यामः। पत्रं पठित्वा स्पष्टं भवति यत् अत्र रूप्यकाणां संख्या अपेक्षिता अस्ति। अतः मञ्जूषायां रूप्यकाणां संख्यायुक्तं पदं पश्यामः। मञ्जूषायां संख्यायुक्तं पदं 500 इति अस्ति। अतः 500 इति संख्यां रिक्तस्थाने पूरयामः। सप्तमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने किञ्चित् क्रियापदम् अपेक्षितम् अस्ति। मञ्जूषायां स्यात् इति क्रियापदम् अस्ति। अतः स्यात् इति क्रियापदं रिक्तस्थाने पूरयामः। अष्टमं रिक्तस्थानं पश्यामः। पत्रस्य अन्ते पुनः नमस्कारवचनं भवति। अतः अत्र तादृशं पदम् अपेक्षितम् अस्ति। मञ्जूषायां नमस्कारवचनयुक्तं पदं प्रणामाः इति अस्ति। अतः प्रणामाः इति पदं रिक्तस्थाने पूरयामः। नवमं रिक्तस्थानं पश्यामः। अत्र पुत्री इति पदं पूरणीयम् अस्ति। पुत्री इति पदं रिक्तस्थाने पूरयामः। दशमं रिक्तस्थानं पश्यामः। अत्र मञ्जूषायां केवलं पत्रालयस्य पिन्कोड् संख्या अवशिष्टा अस्ति। अतः रिक्तस्थाने एतां संख्यां पूरयामः। एकवारं पुनः एतत् पत्रं पठामः। छात्रावासः, राजकीयः विद्यालयः, कोल्कातातः। तिथि 25 दिनाङ्कः, द्वितीयः मासः, 1920 वर्षम्। माननीयाः पितृवर्याः, सादरं प्रणमामि। भवतः पत्रं प्राप्तम्। मम प्रथमसत्रीया परीक्षा समाप्ता। परीक्षापत्राणि अतिशोभनानि जातानि। यावत् परीक्षापरिणामः न आगच्छति तावत् आगामिमासस्य प्रथमसप्ताहे मम विद्यालयस्य अध्यापिकाः अस्मान् शैक्षिकभ्रमणाय भुवनेश्वरं नेष्यन्ति। अहमपि ताभिः सह गन्तुम् इच्छामि। एतदर्थं मया कक्षाध्यापिकायै 500 रूप्यकाणि दातव्यानि सन्ति। अतः यदि अनुमतिः स्यात् तर्हि अहमपि गच्छेयम्। ज्ञानवर्धनार्थम् एतत् अतिरिच्य अवसरं न पश्यामि। अतः कृपया
उपर्युक्तां राशिं प्रेषयित्वा माम् अनुगृहीतां कुर्वन्तु। सर्वेभ्यः प्रणामाः निवेदनीयाः। भवतां प्रियपुत्री सुकन्या। अधुना द्वितीयं पत्रं लिखामः। सौम्यः दिल्लीनगरे वसति। तस्य मित्रं सुमतिः असमप्रदेशे वसति। सौम्येन गणतन्त्रदिवसस्य शोभायात्रायां भागः गृहीतः। सः स्वानुभवान् स्वमित्रं सुमतिं प्रति पत्रे लिखति। मञ्जूषातः पदानि विचित्य पत्रं पूरयन्तु। अधुना पत्रं पठामः। अस्मिन् कुत्र कुत्र रिक्तस्थानानि सन्ति इत्यपि अवगच्छामः। 14 वसन्तविहारः, नवदिल्लीतः। तिथिः 25 दिनाङ्कः, द्वितीयः मासः, 1920 वर्षम्। प्रियसखी सुमते, अत्र कुशलं तत्रास्तु। अहं सज्जायां व्यस्तः आसम्, अतः विलम्बेन तव पत्रस्य उत्तरं ददामि। अस्मिन् वर्षे मयापि गणतन्त्रदिवसस्य शोभायात्रायां भागः। अस्माकं विद्यालयस्य राजपथे स्वकलायाः प्रदर्शनम् अकरोत्। अहं गरवानृत्यस्य आसम्। छात्राणां राष्ट्रगानस्य ओजस्वी ध्वनिः गुञ्जितम् अकरोत्। स्वराष्ट्रस्य सैन्यबलानां पराक्रमप्रदर्शनानि, विचित्रवर्णानि परिदृश्यानि च दृष्ट्वा अहं गौरवान्वितः अस्मि। बाल्यावस्थायाः स्वप्नः तत्र पूर्णः जातः। वन्दनीयौ भवत्याः सौम्यः। आवरणं सविधे सुश्रीसुमति 98 भवतारमार्गः असमप्रदेशः 533277। मञ्जूषायाम् एते शब्दाः सन्ति। पितरौ गृहीतः नमस्ते मम सुहृद् राजपथं वाद्यवृन्दं लोकनृत्यानि गणतन्त्रदिवससमारोहस्य प्रमुखसञ्चालकः। प्रथमं रिक्तस्थानं वयं पश्यामः यत् अत्र नमस्कारवचनस्य आवश्यकता अस्ति, यतोहि पत्रस्य आरम्भे नमस्कारवचनम् उच्यते। मञ्जूषायां नमस्कारवचनं नमस्ते इति अस्ति, अतः रिक्तस्थाने नमस्ते इति पदं पूरयामः। द्वितीयं रिक्तपदं पश्यामश्चेत् अत्र कस्यचित् उत्सवस्य नामपूरीकरणम् अस्ति, यतोहि वाक्यम् अहं सज्जायां व्यस्तः आसम् इति अस्ति, अतः मञ्जूषायाम् उत्सवस्य नाम पश्यामः। सौम्यः गणतन्त्रसमारोहस्य सज्जायां व्यस्तः आसीत्, अतः रिक्तस्थाने गणतन्त्रसमारोहस्य इति पदं पूरयामः। पत्रं पठित्वा ज्ञानं भवति यत् तृतीये रिक्तस्थाने क्रियापदस्य आवश्यकता अस्ति। मञ्जूषायां गृहीतः इति क्रियापदम् अस्ति, अतः गृहीतः इति क्रियापदं रिक्तस्थाने पूरयामः। चतुर्थे रिक्तस्थाने कश्चन एकवचनान्तः कालविशेषः शब्दः अपेक्षितः अस्ति। मञ्जूषायां कलाविशेषः एकवचनान्तः शब्दः वाद्यवृन्दम् इति अस्ति, अतः वाद्यवृन्दम् इति शब्दं रिक्तस्थाने पूरयामः। इदानीं पञ्चमं रिक्तस्थानं पश्यामः। अत्र दायित्वविशेषः कश्चन अपेक्षितः अस्ति। मञ्जूषायां दायित्वविशेषः शब्दः प्रमुखसञ्चालकः इति अस्ति, अतः रिक्तस्थाने प्रमुखसञ्चालकः इति शब्दं पूरयामः।
षष्ठे रिक्तस्थाने स्थानस्य नाम अपेक्षितम् अस्ति। मञ्जूषायां स्थानविशेषः शब्दः राजपथम् इति अस्ति। अतः राजपथम् इति शब्दं रिक्तस्थाने पूरयामः। सप्तमे रिक्तस्थाने कश्चन बहुवचनान्तः नपुंसकलिङ्गशब्दः अपेक्षितः अस्ति। यतोहि वाक्ये विचित्रवर्णानि परिदृश्यानि इति अस्ति। अतः बहुवचनान्तः नपुंसकलिङ्गशब्दः लोकनृत्यानि इति रिक्तस्थाने पूरयामः। अष्टमे रिक्तस्थाने कश्चन सम्बन्धार्थकः शब्दः अपेक्षितः अस्ति। यतोहि अग्रे बाल्यावस्थायाः स्वप्नः तत्र पूर्णः जातः इत्यस्ति। सम्बन्धार्थके शब्दे षष्ठी विभक्तिः भवति। मञ्जूषायां सम्बन्धार्थकं पदं मम इति अस्ति। मम इति पदं रिक्तस्थाने पूरयामः। नवमस्य रिक्तस्थानस्य अग्रिमं पदं पठित्वा ज्ञानं भवति यत् अत्र द्विवचनान्तः शब्दः अपेक्षितः अस्ति। यतोहि अग्रे वन्दनीयौ इति पदम् अस्ति। मञ्जूषायां द्विवचनान्तं पदं पितरौ इति। पितरौ इत्युक्ते माता पिता च। दशमे रिक्तस्थाने मित्रशब्दस्य पर्यायः शब्दः अपेक्षितः अस्ति। मित्रशब्दस्य पर्यायपदं सुहृद् इति अस्ति। अतः सुहृद् इति पदं रिक्तस्थाने पूरयामः। अधुना पुनः एकवारं सम्पूर्णं पत्रं पठामः। A14 वसन्तविहारः नवदिल्लीतः तिथिः 25 दिनाङ्कः द्वितीयः मासः 2020 वर्षम्। प्रियसखी सुमते, नमस्ते। अत्र कुशलं तत्रास्तु। अहं गणतन्त्रदिवससमारोहस्य सज्जायां व्यस्तः आसम्। अतः विलम्बेन तव पत्रस्य उत्तरं ददामि। अस्मिन् वर्षे मयापि गणतन्त्रदिवसस्य शोभायात्रायां भागः गृहीतः। अस्माकं विद्यालयस्य वाद्यवृन्दं राजपथे स्वकलायाः प्रदर्शनम् अकरोत्। अहं गरवानृत्यस्य प्रमुखसञ्चालकः आसम्। छात्राणां राष्ट्रगानस्य ध्वनिः राजपथं गुञ्जितम् अकरोत्। स्वराष्ट्रस्य सैन्यबलानां पराक्रमप्रदर्शनानि, विचित्रवर्णानि, परिदृश्यानि, लोकनृत्यानि च दृष्ट्वा अहं गौरवान्वितः अस्मि। मम बाल्यावस्थायाः स्वप्नः तत्र पूर्णः जातः। भवत्याः सुहृत् सौम्यः इति। सुजाता दिल्लीमहानगरे वसति। तस्याः सखी दिव्या महादेवन् चेन्नैनगरे निवसति। सुजातायाः विद्यालये पर्यावरणविषये एका गोष्ठी जाता। गोष्ठीं वर्णयन्ती सुजाता दिव्यायै पत्रम् एकं लिखति। मञ्जूषातः समुचितपदानि चित्वा पत्रं पूरयन्तु। अधुना पत्रं पठामः। अस्मिन् कुत्र कुत्र रिक्तस्थानानि सन्ति इत्यपि अवलोकयामः। 20 वसन्तविहारः नवदिल्लीतः तिथिः 20 दिनाङ्कः 5मः मासः 2020 वर्षम्। दिव्ये, नमस्ते। ह्यः अस्माकं विद्यालये एका महत्त्वपूर्णा गोष्ठी अभवत्। तत्र महानगरेषु वर्धमानं प्रदूषणं दृष्ट्वा पर्यावरणस्य उपायानां विषये चर्चा अभवत्। गोष्ठ्यां वक्तॄणां विचारसारः आसीत् यत् गृहात् बहिः रथ्यासु च अवकरः न क्षेपणीयः। समये समये जलशुद्धिः करणीया। मार्गेषु, उद्यानेषु, विद्यालयेषु च अधिकाधिकं
आरोपणीयाः। जनजागरणार्थं वृक्षो रक्षति रक्षितः, जलम् एव जीवनम्। एतादृशानि महावाक्यानि पट्टिकासु लिखित्वा यत्र तत्र ध्वनिप्रदूषणं निवारयितुं ध्वनिप्रसारकयन्त्राणां प्रयोगः करणीयः। अस्मिन् विषये भवत्याः विद्यालये किं किं भवति इति मां विस्तरेण लिखतु। पितरौ वन्दनीयौ, भवत्याः सखी। आवरणं सविधे सुश्री 250 मरयापट्टी चेन्नै 641008। मञ्जूषायाम् एते शब्दाः सन्ति: सुजाता, नदीजलेषु, स्नेहस्निग्धे, पर्यावरणविषये, न्यूनतमः वृक्षाः, रक्षणाय, दिव्या महादेवन्, टङ्कनीयानि, जलप्रदूषणनिवारणाय। अधुना रिक्तस्थानानि पूरयामः। प्रथमे रिक्तस्थाने सम्बोधनपदम् अपेक्षितम् अस्ति। मञ्जूषायां स्नेहस्निग्धे इति सम्बोधनपदम् अस्ति, अतः रिक्तस्थाने स्नेहस्निग्धे इति पदं पूरयामः। द्वितीयं रिक्तस्थानं पश्यामः। अत्र गोष्ठ्याः विषये पूरणीयः अस्ति। विद्यालये गोष्ठी पर्यावरणविषये आसीत्, अतः मञ्जूषातः पर्यावरणविषये इति पदं चित्वा रिक्तस्थाने पूरयामः। तृतीये रिक्तस्थाने कश्चन रक्षाविषयकं पदम् अपेक्षितम् अस्ति। मञ्जूषायां रक्षणाय इति रक्षाविषयकं पदम् अस्ति। अधुना रिक्तस्थाने रक्षणाय इति पदं पूरयामः। चतुर्थे रिक्तस्थाने सप्तमी विभक्तेः बहुवचनान्तं किञ्चन पदम् अपेक्षितम् अस्ति। मञ्जूषायां नदीजलेषु इति सप्तमी विभक्तेः बहुवचनान्तं पदम् अस्ति। अधुना रिक्तस्थाने नदीजलेषु इति पदं पूरयामः। पञ्चमं रिक्तस्थानं पश्यामः। अत्र प्रदूषणशब्दयुक्तं किञ्चन पदम् अपेक्षितम् अस्ति। मञ्जूषायां जलप्रदूषणनिवारणाय इति प्रदूषणशब्दयुक्तं पदम् अस्ति। अधुना रिक्तस्थाने जलप्रदूषणनिवारणाय इति पदं पूरयामः। षष्ठं रिक्तस्थानं पश्यामः। उद्यानेषु के आरोपणीयाः भवन्ति? उद्यानेषु वृक्षाः आरोपणीयाः भवन्ति, अतः रिक्तस्थाने वृक्षाः इति पदं पूरयामः। सप्तमे रिक्तपदे क्रियापदम् अपेक्षितम् अस्ति। मञ्जूषायां टङ्कणीयानि इति एकमेव क्रियापदं वर्तते। अधुना टङ्कणीयानि इति क्रियापदं पूरयामः। अष्टमे रिक्तपदे न्यूनार्थकं पदम् अपेक्षितम् अस्ति। मञ्जूषायां न्यूनतमः इति पदम् अस्ति, अतः न्यूनतमः इति पदं रिक्तस्थाने पूरयामः। नवमे रिक्तस्थाने पत्रलेखकस्य नाम अपेक्षितम् अस्ति। पत्रं सुजाता लिखति, अतः अधुना रिक्तस्थाने सुजाता इति पदं पूरयामः। अन्तिमं रिक्तस्थानं पश्यामः। पत्रस्य आवरणे यस्मै पत्रं लिखामः तस्य पत्रसङ्केतः लिख्यते। दिव्या महादेवन् इत्यस्यै पत्रं लिखति, अतः रिक्तस्थाने दिव्या महादेवन् इति पदं पूरयामः। अधुना एकवारं पुनः सम्पूर्णं पत्रं पठामः। 20 वसन्तविहारः, नवदिल्लीतः। तिथिः 20 दिनाङ्कः, 5मः मासः, 1920 वर्षम्। स्नेहस्निग्धे दिव्ये नमस्ते। ह्यः अस्माकं विद्यालये पर्यावरणविषये एका महत्त्वपूर्णा गोष्ठी अभवत्। तत्र महानगरेषु वर्धमानं प्रदूषणं दृष्ट्वा पर्यावरणस्य रक्षणाय उपायानां विषये
चर्चा अभवत्। गोष्ठ्यां वक्तॄणां विचारसारः आसीत् यत् गृहात् बहिः नदीजलेषु रथ्यासु च अवकरः न क्षेपणीयः। जलप्रदूषणनिवारणाय समये समये जलशुद्धिः करणीया। मार्गेषु, उद्यानेषु, विद्यालयेषु च अधिकाधिकं वृक्षाः आरोपणीयाः। जनजागरणार्थं वृक्षो रक्षति रक्षितः, जलम् एव जीवनम्। एतादृशानि महावाक्यानि पट्टिकासु लिखित्वा यत्र तत्र टङ्कणीयानि। ध्वनिप्रदूषणं निवारयितुं ध्वनिप्रसारकयन्त्राणां न्यूनतमः प्रयोगः करणीयः। अस्मिन् विषये भवत्याः विद्यालये किं किं भवति इति मां विस्तरेण लिखतु। पितरौ वन्दनीयौ, भवत्याः सखी सुजाता। विकासः नैनीतालस्थे एकस्मिन् विद्यालये पठति। सः छात्रावासात् अमेरिकावास्तव्यं मित्रं जोसेफं नैनीतालविषये पत्रम् एकं लिखति। मञ्जूषातः पदानि विचित्य पत्रे रिक्तस्थानानि पूरयन्तु। अधुना पत्रं पठामः। अस्मिन् कुत्र कुत्र रिक्तस्थानानि सन्ति इत्यपि अवलोकयामः। छात्रावासः, तिथिः 20 दिनाङ्कः, प्रथमः मासः, 2000 वर्षम्। प्रिया, जोसेफ्, गतमासे आवयोः दूरभाषेण वार्तालापः अभवत्। एव अत्र हिमपातः आरभत। तं द्रष्टुम् अनेके यात्रिणः दूरतः आगताः आसन्। नैनीसरः अत्र एकं विशेषणम् आकर्षणस्थलम् अस्ति। तस्य अपि जलम् आसीत्। तदा तत्र नौकाविहारः तु सम्भवः नासीत्, किन्तु आनन्दिताः आसन्। भयङ्करे शीतेऽपि यात्रिणः चाइनापिक् इति स्थानं द्रष्टुं गताः आसन्। अत्रत्यानि प्राकृतिकदृश्यानि आकर्षकाणि, मनोरमाणि च सन्ति। यात्रिणां समूहं स्थानीयाः आपणिकाः आसन्। भोजनालयेषु आवासः दुर्लभः अभवत्। निवासाय भाटकं प्रवृद्धम् आसीत्। अहम् इच्छामि यत् ईदृशे अवसरे भवानपि भारते आगच्छेत्। पर्वतीयस्थलस्य च आनन्दम्। अग्रिमे डिसेम्बर् मासे, जनवरी मासे वा भवान् अत्र आगमिष्यति इति मे हार्दिकी कामना। सधन्यवादम्। मित्रं विकासः। आवरणम्। सविधे श्रीजोसेफः 2000 पाइन्हास्ट सर्कलः, जिरार्ड्, ओहायो 444420 अमेरिका। मञ्जूषायाम् एते शब्दाः सन्ति। भवतां दृष्ट्वा नैनीतालम् अनुभवेत् मित्रा प्रकोष्ठानां हिमीभूतं। नमो नमः। दिनद्वयानन्तरं स्केटिंग् प्रेमिणः। अधुना रिक्तस्थानानि पूरयामः। प्रथमे रिक्तस्थाने स्थानस्य नाम अपेक्षितम् अस्ति। मञ्जूषायां स्थानस्य नाम नैनीतालम् इति अस्ति। अतः नैनीतालम् इति पदं रिक्तस्थाने पूरयामः। द्वितीयं रिक्तस्थानं पश्यामः। अत्र सम्बोधनपदम् आवश्यकम्। मञ्जूषायां मित्रा इति सम्बोधनपदं वर्तते। अतः मित्रा इति सम्बोधनपदं रिक्तस्थाने पूरयामः। तृतीये रिक्तस्थाने नमस्कारवचनस्य आवश्यकता वर्तते। मञ्जूषायां नमो नमः इति नमस्कारवचनं वर्तते। अतः नमो नमः इति पदं रिक्तस्थाने पूरयामः। चतुर्थं रिक्तस्थानं पश्यामः। अत्र
दिनसूचकं पदम् अपेक्षितम् अस्ति। हिमपातः कदा आरभत? मञ्जूषायां दिनद्वयानन्तरम् इति दिनसूचकं पदं वर्तते। अतः दिनद्वयानन्तरम् इति पदं रिक्तस्थाने पूरयामः। पञ्चमं रिक्तस्थानं पश्यामः। हिमपातानन्तरं जलम् अपि हिमीभूतमेव भवति खलु? अतः रिक्तस्थाने हिमीभूतम् इति पदं पूरयामः। षष्ठं रिक्तस्थानं पश्यामः। जलं हिमीभूतं जातम् अस्ति। तत्र स्केटिंग् क्रीडा भवति। स्केटिंग् क्रीडां कर्तुं के आगच्छन्ति? स्केटिंग् क्रीडां कर्तुं स्केटिंग् प्रेमिणः आगच्छन्ति। अतः रिक्तस्थाने स्केटिंग् प्रेमिणः इति पदं पूरयामः। सप्तमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने क्त्वा प्रत्ययान्तं पदम् अपेक्षितम् अस्ति। मञ्जूषायां क्त्वा प्रत्ययान्तं पदं दृष्ट्वा इति अस्ति। अतः रिक्तस्थाने दृष्ट्वा इति पदं पूरयामः। अष्टमे रिक्तस्थाने निवासार्थकं पदम् अपेक्षितम् अस्ति। मञ्जूषायां निवासार्थकं पदं प्रकोष्ठानाम् इति वर्तते। अतः रिक्तस्थाने प्रकोष्ठानाम् इति पदं पूरयामः। नवमे रिक्तस्थाने क्रियायाः आवश्यकता अस्ति। मञ्जूषायाम् अनुभवेत् इति क्रियापदं वर्तते। अतः अनुभवेत् इति क्रियापदं रिक्तस्थाने पूरयामः। अन्तिमं रिक्तस्थानं पश्यामः। अस्मिन् रिक्तस्थाने भवताम् इति पदम् आवश्यकम् अस्ति। मञ्जूषातः भवताम् इति पदं चित्वा रिक्तस्थाने पूरयामः। अधुना पुनः सम्पूर्णं पत्रं पठामः। छात्रावासः, नैनीतालम्, तिथिः 20 दिनाङ्कः, प्रथमः मासः, 2000 वर्षम्। प्रियमित्रा जोसेफ, नमो नमः। गतमासे आवयोः दूरभाषेण वार्तालापः अभवत्। दिनद्वयानन्तरम् एव अत्र हिमपातः आरभत। तं द्रष्टुम् अनेके यात्रिणः दूरतः आगताः आसन्। नैनीसरः अत्र एकं विशेषम् आकर्षणस्थलम् अस्ति। तस्य अपि जलं हिमीभूतम् आसीत्। तदा तत्र नौकाविहारः तु सम्भवः नासीत्। किन्तु स्केटिंग् प्रेमिणः आनन्दिताः आसन्। भयङ्करे शीतेऽपि यात्रिणः चैनापिक् इति स्थानं द्रष्टुं गताः आसन्। अत्रत्यानि प्राकृतिकदृश्यानि आकर्षकाणि मनोरमाणि च सन्ति। यात्रिणां समूहं दृष्ट्वा स्थानीयाः आपणिकाः आसन्। भोजनालयेषु आवासः दुर्लभः अभवत्। निवासाय प्रकोष्ठानां भाटकं प्रवृद्धम् आसीत्। अहम् इच्छामि यत् ईदृशे अवसरे भवानपि भारते आगच्छेत्। पर्वतीयस्थलस्य च आनन्दम् अनुभवेत्। अग्रिमे डिसेम्बरमासे, जनवरीमासे वा भवान् अत्र आगमिष्यति इति मे हार्दिकी कामना। सधन्यवादम्। भवतां मित्रं विकासः। मित्राणि, पत्रलेखनम् इति पाठः अत्रैव समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। भवतु तावत् शुभमङ्गलम्। धन्यवादः।